मातरः पुत्रे स्निह्यन्ति। अस्तु, इदानीम् अग्रे कः वदिष्यति? चारुलता महाराणा महोदय, भवत्याः अहं नाम स्वीकुर्वन् आसम्, भवती स्वयमेव हस्तं स्थापितवती। वक्ता अस्ति, गुरु वक्तारौ स्तः, प्रवः वक्तारः सन्ति। अस्तु, प्रायः अभवत्। इदानीम् उपपदानामपि किञ्चित् अभ्यासं कुर्मः न? यथा किमपि रोचते, रुच धातूनां प्रयोगे का विभक्तिः? चतुर्थी विभक्तिः। रुच्यर्थाणां प्रीयमाणः, यदि किमपि प्रियमस्ति न, तदा तत्र, अथवा किमपि रोचते इत्युक्ते कस्मिन् तत्र रुच धातुः भवति तदा चतुर्थी विभक्ति। यथा पयोहिमं रोचते, तो पयोहिमं मूलशब्दः, अत्र रोचते इति पदस्य यदा प्रयोगः अभवत् तदा अत्र चतुर्थी विभक्तेः प्रयोगः भविष्यति। बालकः बालकाय, बालकाय पयोहिमं रोचते न, कस्मै किं रोचते इति। किन्तु यत् प्रातिपदिकं नाम कर्म मध्ये चतुर्थी विभक्तिः न भविष्यति। रोचते किन्तु कस्मै किं रोचते, कस्मै यस्मै रोचते तत्रैव चतुर्थी विभक्तिः न। रोचते क्रियायोगे यस्मै रोचते तस्यैव चतुर्थी विभक्तिः भविष्यति। यथा अत्र वाक्यानि पश्यामः। यथा दत्तमस्ति वाक्यं गज इक्षुदण्डः रोचते, तर्हि रोचते इति आसीत्, अनन्तरं किं रोचते? इक्षुदण्डः। तर्हि अत्र इक्षुदण्डाय रोचते इति न, कस्मै रोचते? रोचते एक का डंडा अच्छा लगता है या एक अच्छी लगती है, तो किसे अच्छी लगती है? जानामि। तो अत्र गजाय, गजः अस्ति न, मूल प्रातिपदिक शब्द इति गज। तो रोचते कारणात् अत्र चतुर्थी विभक्तिः भविष्यति। तर्हि गजाय इक्षुदण्डः रोचते। अग्रिमं वाक्यमस्ति मित्र मधुरं रोचते। किं भविष्यति? मित्राय मधुरं रोचते। पिपीलिका गुडः रोचते। पिपीलिकायै गुडं रोचते। अग्रिमं पदमस्ति युवती व्याकरणं रोचते। सम्यक्, शोभनम्। अद्य अवकाशकारणात् बहवः न आगतवन्तः, चलन्तु, चिन्ता मास्तु। तर्हि युवती युवत्यै, अत्र पश्यन्तु, सर्वप्रथमं पुल्लिङ्गशब्दः यथा गज अकारान्त पुल्लिङ्गशब्दः गजाय, चतुर्थी विभक्ति मध्ये गजाय। इकारान्तः अस्ति चेत् यथा मुनि मुनये, हरि हरये, कवि कवये। यदि उकारान्त शब्दः अस्ति यथा गुरु, तर्हि गुरवे, भानु भानवे, शत्रु शत्रवे। ऋकारान्त पदमस्ति तदा तत्र पुल्लिङ्ग पदं किं भविष्यति? यथा पितृ इति पदमस्ति, तस्य चतुर्थी एकवचनं पित्रे। आम्, सम्यक्। अंजलि महोदय बहु सक्रिया, विदुषी अस्ति महोदय। प्रयासं करोमि। अस्तु, एवमेव सर्वे प्रयासं कुर्वन्ति, अहमपि प्रयासं करोमि। नै सर्वः सर्वं जानाति, सर्वज्ञो नास्ति कश्चन, कश्चनपि सर्वं न जानाति। अंजलि महोदया दक्षा अस्ति, सम्यक्, प्रवीणा अपि अस्ति। मित्र तृतीयातः आरभ्य पुल्लिङ्गवदेव रूपं चलति नपुंसकलिङ्गे, अतः मित्र मित्राय। आकारान्ते स्त्रीलिङ्गे अस्ति यत्र पिपीलिका, तर्हि पिपीलिकायै। रमा, वदन्तु।
रमायै प्रतिभा प्रतिभायै प्रतिभायै प्रिया प्रियायै राधा राधायै चारुलता अनुष्ठा इदानीम् ईकारान्ते आगच्छामः युवती युवत्यै युवती नदी नद्यै कुमारी कुमारी कुमार्यै पार्वती पार्वत्यै घटी घट्यै शोधनी नाम इकारान्तपदानाम् एवं भविष्यति। तो इदानीं भवन्तः वदन्तु कस्मै किं किं रोचते, न स्वयमेव भवन्तः वदन्तु। यथा कस्मै इदानीं मह्यं रसगोलकं रोचते। वाह, रसगोलकं तु अस्माभिः एवं स्यात् न, अस्माभिः रसगोलकं रोचते। रोचते तु यः ये पीडिताः भवन्ति सुगर् नाम किम् उच्यते मधुमेह रोगपीडिताः तेऽपि इच्छन्ति, अतः अस्माभिः अथवा सर्वैः रसगोलकं रोचते। महोदय एक प्रश्न अस्ति, रोचते सिर्फ खाने के लिए खाने के लिए क्यों? आपको क्या अच्छा लगता है खाने में ही जरूरी नहीं, हाँ, कपड़ा जो अच्छा हाँ, लगता है उसको ले लीजिए वही ना, जिस ब्रांड का। हाँ। शाकं यदि इच्छति पातुं किमपि इच्छति, पेप्सी थम्स अप माजा इत्यादिकम्, अथवा आम्ररसं निम्बूरसं। भवती मिष्टान्नमेव वदतु, भवती तु नवीन बर्फी पेड़ा इत्यादिकं वदिष्यति चेत् सर्वेषां शब्दानाम् आवश्यकं नास्ति यत् ज्ञानं भवेत्। न महोदय, जैसे मुझे पढ़ना अच्छा लगता है, ये बोलना है, तो रुचक धातु प्रयोग में ला सकते हैं या सिर्फ किमर्थं न वदतु, पूर्वं वाक्यं वदतु तदा तु भवती एवं व्याख्यां करोति। वाक्यं वदतु, अशुद्धं भविष्यति चेत् अहं वदिष्यामि। मह्यं संस्कृत श्लोक संस्कृत श्लोकः रोचते, संस्कृत श्लोक पठनं रोचते, मह्यं संस्कृतं रोचते, मह्यं गायनं रोचते, मह्यं नृत्यं रोचते न, मह्यं नृत्यं न रोचते, क्षम्यतां, मह्यं नृत्यं न रोचते, संगोष्ठी रोचते। मह्यं संस्कृत संभाषणं रोचते। वाह, शोभनम्। सुरभि महोदय बहु हस्तम् उत्थापयति, वदतु वाक्यं, भवत्यै किं रोचते? बालकाय मधुरं रोचते। बालकाय मधुरं रोचते। शिक्षा नायक। महोदय एकः प्रश्नः अस्ति, कः प्रश्न? ध्वनिः नागच्छति भवत्याः। मह्यं तु पुनः वदतु। अहम् आवां वयं, अहम् आवां वयं मतलब अस्मद् रूपम् अस्ति, तत् रोचि भवति रोचते। रोचे भवति अथवा रोचते इति किम्? अहं रोचे, किन्तु अत्र चतुर्थी विभक्तिः अस्ति न। प्रायः अत्र रोचते इत्यस्मिन्
गूढरूपेण प्रसिद्धः, मूलरूपेण तु अत्र रोचे एव न, यतोहि अहम् आवां वयम् इत्यनेन अनुसारेण। यथा अत्र उक्तवान् आसं न, किम् आसीत् मध्ये, तव तु प्रत्ययस्य प्रयोगे न, तव तु प्रत्ययानां प्रयोगं कुर्मः तदा तत्र किम् आसीत् शब्दः कः इदानीं स्मरणे न आगच्छति। तस्मिन् शब्दे इदानीं यः तत्र प्रसिद्धः तद् न भवति न, च वदति उक्तवान् इति, तु वदति इत्यस्य उक्तवान् न भवति। इदानीं कक्षा समाप्ता भवति तदा आगच्छति। तत्र किं भवति, वद धातुः तत्र तवतु प्रत्ययः यदा भवति तस्मिन् किं भवति, उक्तवान् भवति न, उक्तवान् वद धातोः तत्र प्रसिद्धः एका भवति, वद धातुः एका भवति वच धातुः न, तर्हि वद व्यक्तायां वाचि न, उक्तवान् उदित उसके लिए होगा ना, तो के लिए होगा। तत्र उदितवान् इति भवति, वदत् इत्यस्य उदितवान्, उदितवती, उदितवत्। अहं पूर्वं बोधितवान् आसं तथापि कस्यापि स्मरणे नागच्छति। वच धातुः भवति यदा वक्ति, वक्ति भवति तदा तत्र भवति किम्, तदा तत्र उक्तवान् इति भवति। तथैव अत्र रूढः अस्ति, बहवः कोलाहलं भवति महोदय, सर्वं माइक उद्घाटितम्। इसमें नमक वगैरह से डालना था, कल खट्टा था। अंजलि महोदय खट्टा न भवेत्। चलतु, प्रायः समयः जातः एव। कस्यापि अन्यस्य प्रश्नः अस्ति चेत् पश्यामः, अन्यथा एवमेव विलम्बः भवति चेत् महोदय क्षमि किम्, केवलं रोचते धातु मध्ये केवलं वस्तु अस्ति कि अहं सर्वं यत् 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 रोचते भवति अहं वक्तुं शक्नोति मह्यं मम दुहिता रोचते। रोचते, किमर्थं न। चलतु, अत्र एकवारं पश्यन्तु। नमः, स्वस्ति, स्वाहा, स्वधा, अलम्, वषट्, रोचते इत्यादीनां, तथा च क्रुध्यति, द्रुह्यति, असूयति, ईर्ष्यति, स्पृह्यति इत्येतेषाम् उपपदानां योगे अपि चतुर्थी विभक्तिः भवति। नाम नमः भवतु, स्वस्ति भवतु, स्वाहा भवतु, स्वधा, वषट्, अलम्, रोचते, क्रुध्यति न। यदा कोऽपि क्रुध्यति कस्मिन्नपि तदा द्रुह्यति, द्रोहं करोतु, कस्मै अपि क्रुध्यति, कस्मै द्रुह्यति, कस्मै असूयति, कस्मैश्चित् ईर्ष्यति, स्पृह्यति, स्पृहा अस्ति। नाम क्रोधः, द्रोहः, असूया, ईर्ष्या, स्पृहा इत्यादीनां धातूनामपि प्रयोगे अथवा एतेषां समानार्थकपदानामपि योगे चतुर्थी विभक्तिः भवति। क्षम्यतां महोदय, वसट् इत्युक्ते वषट्, तत्र किमस्ति, यथा नमः स्वाहा वदन्ति न, स्वाहा, स्वधा, वषट्, तर्हि अत्र त्रयः एतेषां त्रयाणां प्रयोगः भवति। किन्तु यदा देवानाम् आहुतिं कुर्मः तदा किं वदन्ति, स्वाहा। स्वधा भवति पितॄणां कृते, वषट् अपि एतस्य स्वाहा इत्यस्यैव पर्यायवाची शब्दः, पर्यायः। नाम उसमें है ना विष्णु वषट्कारो। तर्हि देवानां कृते एतस्यपि प्रयोगः भवति। इन्द्राय वषट्, उष्णे वषट् न, तर्हि देवेभ्यः अपि एतस्य स्वाहा भवतु अथवा वषट् भवतु, तस्मिन्नेव अर्थे अस्ति, समानार्थी पदम। आहुति देने के लिए ये भी प्रयोग किया जाता है। धन्यवाद। अस्तु, तर्हि इदानीम् अन्यस्य कस्यापि प्रश्नः न स्यात्, यत् अवशिष्टं तत् श्वः भविष्यति।
प्रश्न अस्ति अस्तु प्रश्न पृच्छ अस्ति महोदय हा पृच्छतु तर्हि भवती अपि पृच्छतु अहं पृच्छामि कि प्रिया महोदय पृच्छति कृपया महोदय पृच्छति जलपति महोदय जलपति धातुरूप भवति किम् हम्म जलपति जलपतः जलपति एव अच्छा एक प्रश्न अस्ति अधुना अपि शम्भुः मम सुहृदः कि देवः भवितुं शक्नोति किम् किम् शम्भुः मम देवः अथवा शम्भुः मम रक्षति शम्भुः मम देवः अस्ति समीचीनं भवती वक्तुं किमिच्छति ज्ञानं न भवति अहं पृच्छामि कि एवं वाक्यं भवितुं शक्नोति कि न सम्यक् अस्ति न? कीदृशं वाक्यं शम्भु मम देवः अथवा शम्भुः समीचीनं शम्भुः मम देवः अस्ति भवतः देवः अस्ति भवत्याः देवः अस्ति अस्माकं देवः अस्ति शम्भुः अस्माकं देवः अस्ति अस्माकं और ये भी बोल सकते हैं ना महोदय कि शम्भुः माम रक्षति होगा कि मम रक्षति होगा रक्ष धातोः प्रयोगे का विभक्तिः द्वितीया ना तृतीया एव मां रक्षति तर्हि माम रक्षति अन्यः कश्चित् अस्तु महोदय मैं पृच्छामि हा भवता उक्तवान् यत् पिपीलिकायै गुडं रोचते चिन्तयामि गुडं न भवति गुडः रोचते गुडः एव तु आसीत् खलु अहं चिन्तयामि गुडः भवति गुडः एव तु आसीत् तत्र गुडं तु न आसीत् गुडः एव तु आसीत् गुडं भवान् उक्तवान् गुडं अस्तु तर्हि क्षमस्व गुडः रोचते महोदय रक्ष धातुयोगे द्वितीया या तृतीया इदानीं भवती किं श्रुतवती रक्ष किमपि सूत्रं जानाति स्मरणे अस्ति वा तृतीयायां तृतीया कथम् उदाहरणं लगी थी मैंने कहा द्वितीया कहा या तृतीया का थोड़ा वो हो रहा था तो तृतीया है ना महोदय द्वितीया अच्छा द्वितीया ठीक है धन्यवाद अस्तु अन्यः कः आसीत् हा प्रिया महोदय अन्तिमरूपेण शीघ्रं सपात् महोदय ये वाक्य है मह्यं तु प्रसादं रोचते सम्यक् वा? सम्यक् अब इसमें प्रसाद में मोदक प्रसाद में जो जो अच्छा लगता है वो सब हो जाएगा चिंता मास्तु मोदकम रोचते लड्डुकम रोचते मिष्टान्नम रोचते क्षीरम रोचते यद यद रोचते तत् सर्वम जो आपको अच्छा लगता हो किम तो किं रोचते मह्यं सर्वमपि रोचते हाँ सर्वं मह्यं मिष्टान्नमपि रोचते लावणिकमपि रोचते सर्वं खादामि कार्यवेला साकं ये जानने के प्रयास कर रही हूँ कि महोदय आप जो बोलेंगे ना वो किस तरह से क्या क्या बोल रहे हैं वदतु इदानीं समयः तावत् नास्ति मम परीक्षा अस्ति भवतां समयः केवलं 9:00 भवति केवलं त्वां शिष्य अस्ति हरि ओम हाँ इदानीं वार्ता अधिका भविष्यति श्वः पश्यामः प्रश्नः भवति चेत् 10 निमेषपूर्वमेव कक्षा अधिकः प्रश्नः भवति न यतोहि समयः नमो नमः परीक्षा अस्ति मम षोडशे अतः अधिकं कालं यावत् तत्र स्थातुं न शक्नोमि महोदय आपसे तो सीखते हैं हाँ तो उक्तवान् मह्यं सर्वमपि रोचते उक्तवान् न चलन्तु तर्हि मिलामः ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शान्तिः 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 तत्र मन्ये भव
किम हाँ स्व भविष्यति हाँ ध्वनि नागच्छति स्म लैपटॉप अत्र पिधानम् अभवत् सङ्गणकस्य अतः मम ध्वनि गच्छति हाँ गच्छति आगच्छति मम दायित्वमस्ति अत्र शान्तिपाठ कृते एव अस्तु तर्हि अहं करोतु करोतु यदि आज्ञा भविष्यति तर्हि हाँ करोतु महोदय करोतु शान्ति शान्ति